मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणमहीयन्ते तवा एतस्रतस्रस्रतुर्था सतस्रस्रतस्रोऽव्याहितयः तयो वेद स्ववेद ब्रह्म सर्वेऽस्मै देवावलिमा वहन्ति स्वय एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तनैवावलम्बते सेन्द्रयोनिः यत्राशौ शान्तो विवर्तते यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतिष्ठिति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि।